श्रीर्वच्चिष्यमायुष्यमारोग्यमायुधाक्षुषामानं महीयते धान्यं धनं वशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः वस्त्राणि वसावसादे युवोरच्छिद्रामन्तरो सर्गाः अमातिरमृतानि विश्वरूपेण मित्रा वरुणा सजेते यापरनेर्या बला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानं च चन्द्रगुंहसः यो वैतां ब्रह्मणो वेदामृतेनामृताम्बुरीं तस्मै ब्रह्मज ब्रह्मा च आयुकीर्तिं प्रजां ततुः भागधेयेनैवैनं प्रणयते ब्राह्मणार्षेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरते यावदेवै देवतास्ताः सर्वा वेदविद ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्वर्यात्मा श्रीरङ्गे एता एव देवता प्रीणादि पर्याप्य अनन्तरायाय सर्वस्तोमोदिरात्रोत्तममहद्भवति सर्वस्यार्थे सर्वस्य दिक्षे सर्वमेव तेनाप्नोति सर्वं जयति शतं जीव शरदो वर्धमान इत्यभिनिगमो भवति शतमिति शतं दीर्घमायुर्मरुतेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्विन्युरदेमर्पयेन्द्रावदेमवजिते मिहावः अयं मुहूर्ता परमेष्टि सुवर्चा समानानाम् उत्तमश्लोको अस्तु पश्यति पुत्रं पश्यति पौत्रं प्रजया प्रजभिर्मिथुनैर्जायते यस्यैवं विदिशोऽग्निहोत्रं जग्वते यौचेन एवं वेद उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् ओम नमस्तुते दक्षिणदिग्भागे यमो देवता प्रसादात् आयुष्याभिवर्धनमस्तुते पश्चिमदिग्भागे वरुणो देवता वर्णप्रसादात् पुत्रपौत्राभिवर्धनमस्तुते उत्तरदिग्वंशाभिवृद्धिरस्तु दीर्घसुमङ्गली सिद्धिरस्तु नवो नवो भवति जायमानः केतुर्युधा मे चक्रे कल्याणः నోట్లో పెట్టింది రాయాలి కొద్దిగా ప్రసాద్ హలో మిమ్మల్నే యోయో టీవీ యాప్ డౌన్లోడ్ చేసుకున్నారా? ఇంకా లేదా? మీ యాప్ స్టోర్కి వెళ్ళి వెంటనే డౌన్లోడ్ చేసుకోండి.